भविष्यपुराणम् उत्तरपर्व चतुर्दशाधिकशततमोऽध्यायः। शनैश्चरव्रत माहात्म्यवर्णनम्। श्रीकृष्ण उवाच। पुरा त्रेतायुगे पार्थ नावर्षत् पाकशासनः कथञ्चित् अनयाद्राज्ञस्तस्य राष्ट्रे समन्ततः। ततो राष्ट्रं क्षुधाविष्टं बभूवातीव दारुणम्। पतङ्गमूषिकाकीर्णं चोरव्यालभयाकुलम्। तस्मिन् घोराकुले काले सपत्नीकः स बालकः कौशिकस्वगृहं त्यक्त्वा परराष्ट्रमगच्छनैः। मार्गेऽथ गच्छता तेन कौशिकेन महर्षिणा त्यक्तस्य बालको एको दुर्भरं च कुटुम्बकम्। तस्मिन् काले विशेषेण क्षीणेनौषधी सञ्चये कृत्वा ते निर्घृणं कर्म गतोऽसौ कौशिको मुनिः। सोऽपि बालो रुदन्दीनो दिशो वीक्ष्य स्थितः पथे उत्थाय पिप्पलस्याधः फलान्यत्वं प्रचक्रमे। कोपे जलं पपौ नित्यं तत्रैवाश्रममण्डले कृत्वा सम्यक् स्थितो रौद्रं तेऽपि च विपुलं तपः। अथ जगाम भगवान् नारदो वेदपारगः तं दृष्ट्वा दीनवदनं क्षुधार्तं द्विजपोतकम्। दयया तस्य संस्कारं चक्रे मौञ्ज्यादिबन्धनं वेदानध्यापयामास स रहस्य पदक्रमान्। ददौ च वैष्णवं मन्त्रं द्वादशाक्षरमित्युत। वेदाभ्यासरतस्यास्य विष्णुध्यानपरस्य च प्रत्यहं पिप्पलादस्य विष्णुप्रत्यक्षतां ययो। वैनतेयसमारूढो नीलोत्पलदलच्छविः चतुर्भुज पीतवासाः शङ्खचक्रगदाधरः। स उवाच तदा तुष्टो वरं ब्रूयीयमिच्छसि। तच्छ्रुत्वा नारदमुखं समालोक्य शिशुस्तदा नारदेनाप्यनुज्ञातो ज्ञानविद्यामयाचत। दत्त्वा ज्ञानं सोपदेशं योगाभ्यासं च निर्मलम्। नागरिगमनो विष्णोस्तत्रैवान्तर्हितोऽभवत्। ततो राजन् महाज्ञानी महर्षि स शेषोस्तदा नारदं परिपप्रच्छ केनाहं पीडितो मुने। ग्रहेणाग्रहभूतेन बालरूपोऽपि दुःखितः। न मे पिता न मे माता जीवितोऽस्म्यति पीडया। ब्राह्मण्यं भवता दत्तं दैवान् मम द्विजोत्तम। इत्तच्छ्रुत्वा शिशोर्वाक्यं कथयामास नारदः। शनैश्चरेण क्रूरेण ग्रहेण त्वं हि पीडितः। पीडितश्च समस्तोऽपि देशोऽयं मन्दचारिणाम्। तेनैतत्ते फलं प्राप्तं सैष सौरी शनैश्चरः। प्रज्वलन्नतिदर्पेण स्फुरतीव नभस्तले। एवमुक्त शिशुक्रोधात् प्रज्ज्वालेव पावकः। आलोक्य गगनाद्भूमौ पातयामास वैशनिं
पतमानो गिरे शृङ्गात् भग्नकञ्ज बभूवः धरण्यां पतितं दृष्ट्वा भास्करात्मज मातुरम् नरीनर्ति भुजक्षेपैर्नारदो ह्यष्टमानसः हर्षदेवान् अथहूय दर्शयामास तं शनिम् अथ देवास्तथा प्राप्ता ब्रह्मरुद्रेन्द्रपावकाः शनैः संशमयासोर उच्चुश्चेदं ऋषिं च तम् स्वस्ति तेस्तु महाभाग पिप्पलाद महामुने भद्रं तेऽत्र कृतं नाम नारदेन महर्षिणा अन्वर्थयुक्तं विप्रेन्द्र जीवितं पिप्पलादनात् भगवन् पिप्पलान्यत्वा जीवितोऽसि यतो मुने ततश्च पिप्पलादिति ख्यातिं लोके गमिष्यसि ये च त्वां पूजयिष्यन्ति स्नात्वा पुष्पैर्महाऋषिम् इहाश्रमे समभ्येत्य रूपेऽस्मिन् भक्तिभाविताः सप्तजन्मान्तरं यावत् पुत्रपौत्रानुगामिनः न तेषां बाधिका सत्यं ग्रहपीडा भविष्यति स्मरिष्यन्ति ये च त्वां पिप्पलादीति नामतः तेषां शनैश्चरकृता पीडा न प्रभविष्यति क्षमस्वस्य महाभाग निर्दोषोऽयं ग्रहग्रणीः चरन् वृक्षं शनैरेष शुभाशुभफलप्रदः हतः साध्यग्रहाश्चैत्ये न भवन्ति कदाचन बलिहोम नमस्कारैः शान्तिं यच्छन्ति पूजिताः अथोऽर्थमस्य दिवसे स्नानमभ्यङ्गपूर्वकम् कार्यं देयं च विप्राणां तैलमभ्यङ्गहेतवे यस्तु संवत्सरं यावत् प्राप्ते शनिदिने नरः तैलं ददाति विप्राणां स्वशक्त्यान्यजनेऽपि च ततः संवत्सरस्यान्ते प्राप्ते तस्य दिनं पुनः लोहैः सङ्घटितं सौर्यं तैलमध्ये विनिक्षिपेत् लोहभाण्डकमध्यस्थं कृष्णवस्त्रयुगच्छदम् कृष्णगोदक्षिणायुक्तं कृष्णकम्बलशायिनं तिलतैलेन च स्नानं कृष्णपुष्पैः सुपूजितम् कृष्णगन्धैः कृष्णधूपैः कृशराण्यैस्तिलोदनैः पूजयित्वा सूर्यपुत्रं ब्राह्मणाय निवेदयेत् मन्त्रेणानेन ब्रह्मर्षे शन्नो दीवीति भक्तिमान् इतरेषां तु वर्णानां शृणु मन्त्रं द्विजोत्तम क्रूरावलोकनवशात् भुवनं नाशयिष्यति यो ग्रहोरुष्टः तुष्टो धनकनकसुखं ददाति सौरिशनैश्चरः पातु यत्पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने सौरिर्निजं मन्त्रं शृणु कामफलप्रदम् क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् नमोऽर्कपुत्राय शनैश्चराय
निहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च प्रलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने य एभिर्नामभिस्तौति तस्य तुष्टो भवाम्यहम् मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति एवमोचे शनिपूर्वम् अतस्तं ब्राह्मणे ददेत् एवमेतद्व्रतं विप्र एच्चरिष्यन्ति मानवाः स्थावरे स्थावरे प्राप्ते वत्सरं यावदेव तु तेषां शानैश्चरीपीडा देशेऽपि न भविष्यति एवमुक्त्वा सुराः सर्वे प्रतिजग्मुर्यथा गतम् शनैश्चरोऽपि स्वस्थाने गृहान्तेके प्रतिष्ठितः पिप्पलादोऽपि ब्रह्माज्ञां प्रतिपालयन् शनैश्चरं तु सम्पूज्य तुष्टावरचिताञ्जलिः कोणस्तपिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरि शनैश्चरो मोदः प्रियतां मे ग्रहोत्तमः शनैश्चरमिति स्तुत्वा पिप्पलादो महामुनिः के प्रज्वलन् विमानस्थो दृश्यतेऽद्यापि मानवैः इदं शनैश्चराख्यानं ये श्रोष्यन्ति समाहिताः तेषां कुरु वरश्रेष्ठ शनिपीडां न दास्यति कृष्णायसेन घटितां ग्रहराजमूर्तिं लोये निधाय कलशे तिलतैलपूर्णे या ब्राह्मणाय रविजं प्रददाति भक्त्या पीडा शनैश्चरकृता न हि बाधते तम् पीडा शनैश्चरकृता न हि बाधते तम् इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे शनैश्चरव्रतवर्णनं नाम 1400तमोऽध्यायः।